साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। बाणवाणिरसिकाः सुरसरस्वतीभण्डागारस्य पोषणे च तत्पराः महापुण्याः परिवारस्य सदस्याः मातृयज्ञसमुदायतः अयं विषयः यत् सर्वे अद्य सम्मिलिताः संस्कृतभाषायाः सुरक्षार्थं संस्कृतशास्त्राणां संवर्धनार्थं ये संस्कृतशास्त्राणां परिवारस्य अयमेव प्रायशः वर्षत्रयात् पूर्वमेव प्रारब्धः अद्यापि अविच्छिन्नधारया एव प्रतिभानुवासरम् अस्य कार्यक्रमः प्रचलन्ति। आदौ शतसंख्यकानां शास्त्राणां व्याख्यानं जातम् आचार्यः स्मारकात्, पुनश्च शास्त्रार्थसभा अस्माभिः प्रायोजिता। इदानीं महाकाव्यानां काव्यानां च चर्चा विषयिणी एका धारा अस्माभिः प्रारब्धा। अद्य तस्याः धारायाः द्वितीयं व्याख्यानं शतज्ञानदीपव्याख्यानानन्तरम् इदानीं शतकाव्यव्याख्यानस्य धारा प्रारभ्यते। द्वितीयव्याख्यानार्थम् एव समागताः सन्ति श्यामाप्रसाद मुखर्जी विश्वविद्यालयस्य वरिष्ठाः आचार्याः गवेषकाः संस्कृतसाहित्यस्य धुरन्धराः आचार्याः धनञ्जय वासुदेव द्विवेदी महोदयाः संयोजनार्थम् अस्माभिः संयुक्ताः सन्ति। महामान्याः युवानः विद्वांसः संस्कृतकविता रचनक्षेत्रे कविता पर्यालोचनक्षेत्रे ये तव धुरन्धराः भवन्ति अस्माकं भ्रातृवर्याः हरियाणा संस्कृतविद्यापीठे कार्यरताः आचार्याः राधावल्लभ शर्मा अस्माकं कार्यक्रमस्य मुख्यातिथयः इमे भवन्ति। धनञ्जय वासुदेव द्विवेदी महोदयाः मुख्यः नाम सभापतयः, न तावत् अहं सभापतयः वदामि, ते तु अस्माकं पितृकल्पाः पालकाः रक्षकाः आचार्य हरिकृष्ण सरस्वती महोदया। अद्य स्वागतभाषणार्थम् अस्माभिः संयुक्ताः सन्ति जगन्नाथ संस्कृत विश्वविद्यालयस्य आचार्यचराः देशे देशे ख्यातनामानः आचार्य प्रमोदचन्द्र मिश्रवर्याः, अपि च वेद मंत्रेण एव मंगलवाक्यम् उपस्थापयितुम् अस्माभिः सन्नद्धाः सन्ति आचार्याः दुर्गाशरणरथ महोदयाः। इमे सर्वे आचार्याः अद्य अस्माभिः सम्मिलिताः सन्ति। एतान् विहाय कन्याकुमारीतः प्रारभ्य काश्मीरं यावत् महाराष्ट्रतः प्रारभ्य आसाम यावत् अत्र विद्वांसः सन्ति। अत्र ये विद्वांसः सन्ति तेऽपि कलस्पर्शि विद्वांसः अद्य श्रोतृत्वेन अत्र उपस्थिताः सन्ति। प्रीति पुजारा महोदया तत्र सन्ति, पश्यन्तु पूर्णचन्द्र उपाध्याय महोदया सन्ति राजस्थानतः एव, केरलतः सन्ति पि नारायण महोदयाः, पलवलतः बहवः जनाः एव सन्ति, अस्माकं पश्चिमबङ्गतः बहवः जनाः अत्र विद्वांसः सन्ति, आसामतः अरुणिमा शर्मा अस्ति। अनेनैव प्रकारेण प्रायशः भारतवर्षस्य बहुषु क्षेत्रेषु अद्य विद्वांसः समागताः सन्ति। सर्वे समागच्छन्ति समागच्छन्ति। अतः अस्माकं संस्कृतसुरक्षायाः या यात्रा चलति सा तु बलवती नास्ति तत्सन्देहस्य अवसरमन्याः। इदानीं कार्यक्रमस्य संयोजनार्थमहं प्रार्थये अस्माकं युवानः भ्रातरः शास्त्रैकधन्याः आचार्यः राधावल्लभ शर्माणः महोदयः। राधावल्लभ शर्माणः इदानीं सम्प्रार्थ्यन्ते एव कार्यक्रमं प्रारम्भयिष्यन्ति नान्दीवाक्येन। आदौ नान्दीवाक्यं, तदनन्तरं स्वागतभाषणं, ततः आचार्याणां भाषणं। हरे कृष्ण सरस्वती महोदय। अतः एव व्याख्यानम् अस्तु। तर्हि प्रारभ्यतां राधावल्लभ शर्मा। अस्तु, धन्यवादाः आचार्येभ्यः, अस्य कार्यक्रमस्य समन्वयकवर्येभ्यः आचार्येभ्यः
सरथीभ्यः बुद्धेश्वर षडङ्गी महाशयेभ्यः महदिदं प्रमोदस्थानम् अस्मन् सर्वेषां संस्कृतानुरागिणां विद्वत्तल्लजानां समेषामपि यदद्य व्यास परिवार द्वारा महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र द्वारा अयं कार्यक्रमः अस्माभिः समनुष्ठितः वर्तते। अस्माभिः अयं कार्यक्रमः समनुष्ठीयते। तदर्थम् अत्र ये समवेताः सन्ति तेषां सर्वेषां महार्घरत्नानाम् आचार्याणां समेषामपि अत्र भूयो भूयः स्वागतम् अभिनन्दनम् अभिवन्दनं च अहं करोमि। अत्र आदौ तावत् अत्र समुपस्थिताः सन्ति अस्माकं मुख्यवक्तारः डॉक्टर धनंजय वासुदेव द्विवेदी महाभागाः, पुनश्च स्वागतभाषणाय अत्र समुपस्थिताः सन्ति अस्माकं गुरवः आचार्याः प्रमोदचन्द्र मिश्र महाभागाः, सुप्रख्याताः संस्कृतकवयः। पुनश्च अत्र परिचयं प्रदातुम् अस्माकं सर्वेषां संस्कृतकुलरत्नानाम् संस्कृतकुलस्य रत्नभूताः अस्माकं सर्वेषाम् आचार्याः प्रातस्मरणीयाः वन्दनीयाः श्रद्धेयाः आचार्याः हरे कृष्ण शतपथी महाभागाः अत्र समुपस्थिताः सन्ति परिचयं प्रदातुं। पुनश्च अत्र ये सर्वेपि अत्र समुपस्थिताः संयुक्ताः सन्ति आभासीय पटलेऽस्मिन्, तेषां सर्वेषाम् अहं भूयो भूयः स्वागतम् अभिनन्दनम् अभिवन्दनं च करोमि। इदानीम् अस्माकं काचित् परम्परा वर्तते, भारतीया सा परम्परा अस्ति, महनीया सा परम्परा वर्तते। तां परम्परां निभालयितुं तां च परम्परां सम्यक् आचरितुम् आदौ तावत् वैदिकं मङ्गलम् अथवा मङ्गलाचरणं भवति। मङ्गलाचरण प्रस्तुति अत्र भवेत्। तदर्थम् अत्र मङ्गलाचरणाय अहं दुर्गाशरणरथ महाभागम् अत्र सम्प्रार्थये। ते अत्र आगच्छन्तु, पुनश्च मङ्गलाचरणं च कुर्वन्तु। डॉक्टर दुर्गाशरणरथ महाभागाः। श्री गुरुभ्यो नमः। हरिः ओम्। यज्ञो देवानां प्रत्येति सोमनमादित्यासो होतां प्रलयन्तः आवो कर्पाची सुमतर्वो वृत्त्यादग्मुः अस्चद्यावो रिवो वित्तरासोदादित्येभ्यस्तवा विवस्वानो आदित्यैषते सोमपीठस्तस्मिन्वत्स्वा श्रदस्मै न रोवचोसे दधात न यदाशीर्दादम्पोति वाममश्नुतः पुमान् पुत्रो जायते विन्दते वशवधा विश्वाहारप एधते गृहे यस्ते पराणः पशुषु प्रविष्टो देवानां विष्टावो नियोवीतस्ते आत्मन्वान् सोमघृतवान् हि भूतवाग्निं गत्सस्वर्यजमानाय विन्द। हरिः ओम्। धन्यवादाः डॉक्टर दुर्गा शरणरथ महाभागीभ्यः। इदानीं क्रमः वर्तते, अहं सविनयं समनुरुन्धे आचार्य चरणाय प्रमोदचन्द्र मिश्र महाभागीभ्यः आचार्य चरणेभ्यः अहं सविनयं समनुरुन्धे स्वागत भाषणाय। डॉक्टर धनंजय वासुदेव द्विवेदी महाभागः अस्माकं मुख्यवक्तारः सन्ति। तेषां मुख्यवक्तॄणाम् अस्माकं समेषामपि प्रियभाजनानां धनंजय वासुदेव द्विवेदी महाभागानां स्वागतीकर्तुम् अहं सविनयं समनुरुन्धे आचार्य चरणेभ्यः प्रमोदचन्द्र मिश्र महाभागीभ्यः कृपया एतेषां महाभागानां स्वागतिकं स्वागतं च कुर्वन्तु। आचार्याः प्रमोदचन्द्र। चतुर्मुखं भोज वनहंसवधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती अस्माकं सर्वे जत्
व्यासश्री पक्षतः अपूर्वोऽयं कश्चित् कार्यक्रमः प्रति रविवासरं समायोज्यते। अत्र अस्माकं सर्वेषां वन्दनीयाः आचार्याः अध्यक्षतां कुर्वन्ति। आचार्यः हरे कृष्ण सत्पथि शर्माणः, येषाम् अध्यक्षभाषणं वयं प्रति रविवासरं शृणुमः, तथापि पुनः श्रोतुकामा वयम्। किमत्र रहस्यं वर्तते, किञ्चित् रहस्यं तदेव व्याकरोमि। अपूर्वं यद्वचो रम्यं तत्त्वपूर्णं सुभाषितम्। स्वागतं स्वागतं तेषां श्रीहरे कृष्ण योगिनाम्। हरे कृष्ण सत्पथि महोदयः अस्माकम् अध्यक्षवर्याः एते तु तथ्यतः योगिनः भवन्ति। यथा योगिनः प्रतिभानेत्राः भवन्ति, यः कोऽपि विषयः आगच्छतु नाम तद्विषये तत्क्षणात् अपूर्वं व्याख्यानं प्रदातुं येषां सुमहती शक्तिः विद्यते, तादृशा प्रतिभाधराः भवन्ति अस्माकम् आचार्याः। अपूर्वं यद् वचः रम्यं, येषां वचनम् अपूर्वम् अर्थात् पूर्वं कदापि केन तत् श्रुतं न स्यात् कदाचित्। यदा तेषां मुखतः वयं शृण्मः तथा अस्माकं सर्वेषां प्रतिभाति अपूर्वं यद् वचो रम्यं तत्त्वपूर्णं सुभाषितं, तत् तत्त्वपूर्णं भाषणं श्रूयते। केवलं वचनं न, तत्र च तत्त्वं परिपूर्णं दृश्यते। तेन सार्धं तद्वचनं सुभाषितत्वं प्राप्नोति। सर्वं वचनं सदापि सुभाषितत्वं न लभते, परन्तु तेषां वचनं शृण्मः तदेव श्रवणानन्तरं वयं जानीमः किञ्चित् सुभाषितं शृण्मः। एवं तत्त्वपूर्णं भाषणं येषां प्रति रविवासरम् अस्माभिः श्रूयते। अस्माकं परमसौभाग्यात् ये अस्माकम् उपरि कृपया एव अध्यक्षपदं वहन्ति, तेषां सुस्वागतं वयं कुर्मः। आदौ सभापतिवर्याणाम्, अध्यक्षमहोदयानां, हरे कृष्ण सत्पथि महाभागानाम्। अपूर्वं यद्वचो रम्यं तत्त्वपूर्णं सुभाषितं। स्वागतं स्वागतं तेषां श्रीहरे कृष्ण योगिनाम्। अद्य वयं जानीमः व्यासश्री परिवारस्य अस्मिन् कार्यक्रमे 74 संख्यकाः सहयोगिनः सन्ति। क्रमशः प्रतिक्षणम् अनुक्षणं वर्धते संख्या। कारणं किम्? कारणम् एकमेव, यत् अद्य यद् विषयवस्तु संयुक्तम् अस्ति तदेव सर्वोत्तमम्। किमर्थमिति? विषयः वर्तते शिशुपालवधे गवेषणाधारा। इदं यत् शिशुपालवधं महाकाव्यं यद्विषये बहूनि आभाणकानि सन्ति। यथा केचित् कथयन्ति नवसर्गे गते माघे नवशब्दो न विद्यते। एवं भूतम् अपूर्वं यत् काव्यं यस्य अनुसरणेन केचित् जीवनम् अपि यापयन्ति। जनाः कथयन्ति माघे मेघे गतं वय, पुनश्च काव्येषु माघः। अनेकानि काव्यानि संस्कृतजगति सन्ति, परन्तु माघसदृशं काव्यं नास्ति इति सर्वेषां विदुषाम् अभिमतं वर्तते। ततः स्वीकुर्वन्ति गवेषकाः माघे सन्ति त्रयो गुणाः। गतरविवासरे अस्माभिः श्रुतं भारवेः वचनं, यत्र अर्थगौरवमासीत्। अस्माभिः श्रुतम् अत्यन्तम् आह्लादकरं तद् भाषणम् आसीत्। अद्य वयं शृणुमः श्रोष्यामः माघकाव्यविषये। माघे सन्ति त्रयो गुणाः, यथा उपमा, यथा अर्थगौरवं, तथा पदलालित्यं। किं नास्ति माघे? एतदर्थं तस्य शुश्रूषवः प्रतिक्षणं वर्धन्ते। परन्तु कथं श्रोष्यामः? अत्र ये उपस्थापयिष्यन्ति एतद् विषयं ते भवन्ति धनञ्जय वासुदेव द्विवेदिनः। धनञ्जय वासुदेव द्विवेदिनः आधारपुरुषाः
डॉक्टर श्यामा प्रसाद मुखर्जी विश्वविद्यालयस्य राञ्चीतः झारखण्डतः एतेव समागताः सन्ति। अस्मान् बोधयिष्यन्ति शिशुपालवध विषये, माघकाव्य विषये। येषां नाम्नि धनञ्जयता अस्ति, वासुदेवता च अस्ति। अपूर्वम् अर्जुनस्य श्रीकृष्णस्य उभयत्र च समागमः अत्र परिप्राप्यते। वयं पश्यामः नाम्नि धनञ्जयो तेषां वासुदेवस्तथान्वितः वेदद्वये गतिर्जेषां द्विवेदी। अतः ते अद्यैवाधारपुरुषाः, अद्यैव ते आधारपुरुषाः सन्ति। यत्र अर्जुनत्वं वर्तते श्रीकृष्णत्वं च वर्तते। तादृशानां आधारपुरुषाणां वयं स्वागतं कुर्मः। धनञ्जय वासुदेवो, धनञ्जय वासुदेवः काव्यविज्ञाद्विवेदिनः, तेषां सुस्वागतं कुर्वे माघकाव्यविवेचने। माघकाव्यविवेचने तेषाम् आचार्यवर्याणां वयं स्वागतं सुस्वागतं व्याहरामः। न केवलम् एतत्, अद्य राधावल्लभशर्माणः अस्माकं संयोजकाः सन्ति, तेषामपि वयं स्वागतं कुर्मः। संयोजकानां सुधियां राधावल्लभशर्मणां सादरं स्वागतं कुर्वे व्यासश्री काव्यमण्डपे। सम्प्रति व्यासश्री काव्यमण्डपे वयं भवामः। काव्यस्य एवं मधुरता कथं, यतः काव्यामृतरसेनान्तश्चमत्कारो वितन्यते। काव्यामृतरसेन कश्चित् अन्तश्चमत्कारः प्राप्यते। तदर्थं वयं सर्वे समवेताः, न केवलं वयं अपि तु अस्माकं समन्वयकाः अपि सन्ति। बुद्धेश्वर षडङ्गिनः श्री सीताराम वैदिक संस्कृत महाविद्यालयस्य आचार्याः कोलकातातः निरन्तरं एते अस्मान् संयोजयन्ति। अतः तेषामपि वयं स्वागतं कुर्मः। समन्वयकवर्याणां बुद्धेश्वर षडङ्गिनां स्वागतं शुद्धबुद्धीनां निष्ठापरसुकर्मिणां। शुद्धबुद्धयः एते भवन्ति, यतः काव्यतत्त्वे तेषां मतिः रमते। अतः शुद्धबुद्धीनां एतेषां निष्ठापराणां सुकर्मिणां, निष्ठापर सुकर्मिणः एते प्रतिरविवासरं कदापि विश्रामं न गृह्णन्ति। वयं कदाचित् विश्रामं गृह्णीमः, ते तथा न कुर्वन्ति। वर्षत्रयं गतं एते कदापि विश्रामम् अगृहीत्वा कार्यक्रमं चालयन्ति। अस्माकं काव्यरसास्वादने एते परमसहायकाः संयोजकाः समन्वयकाः। अतः समन्वयकवर्याणां बुद्धेश्वर षडङ्गिनां स्वागतं शुद्धबुद्धीनां निष्ठापरसुकर्मिणां। केवलम् एतत् न, वयं सम्प्रति एव ज्ञातवन्तः समग्रस्य भारतवर्षस्य प्रसिद्धाः विद्वांसः नहि, छात्राः गवेषकाः सर्वे अत्र संयुक्ताः सन्ति। समागतानां बुधकोविदानां काव्यामृतस्वादन तत्पराणां, समागतानां एतेषां बुधकोविदानां काव्यामृत आस्वादन तत्पराणां वयं स्वागतं कुर्मः। न केवलं बुधानां अपि तु सुस्वागतं स्वागतमत्र कुर्वे विद्याधराणां नवभास्कराणां। ये नवभास्कराः, नवोदिताः छात्राः गवेषकाः आगच्छन्ति, तेपि अत्र संयुक्ताः सन्ति। अतः सर्वेषां विदुषां, सर्वेषां गवेषकाणां, सर्वेषां छात्राणां वयं स्वागतं सुस्वागतं व्याहरामः। समागतानां बुधकोविदानां काव्यामृतास्वादन तत्पराणां सुस्वागतं स्वागतमत्र पूर्वे विद्याधराणां नवभास्कराणां। जयतु भारतं, जयतु संस्कृतम्। अभी सतपति जी सुललितं सरसं मनोहल्लादकरम् इदं स्वागत भाषणम् आसीत्।
आचार्यवर्येभ्यः प्रसिद्ध कोविदेभ्यः प्रख्यात समालोचकेभ्यः वंदनीयेभ्यः प्रमोदचंद्र मिश्र महाभागेभ्यः आधमरण्यं बिभर्मि कृतवेदित्वं च समर्पयामि। अत्र समुपस्थिताः सन्ति अस्माकं सर्वेषां कुलगुरवः सुप्रख्याताः आचार्याः विद्वन् मचर्चिकाः सर्वदिक् प्रथित यशस्काः आचार्याः हरे कृष्ण शतपथी महाभागाः। वस्तुतः किम् अहं परिचये किं वा वदामि, तेषां परिचयः अस्मिन् संस्कृतकुले अस्मिन् न केवलं भारते अपितु सम्पूर्णेऽपि संसारे को वा न जानाति, प्रायः सर्वेपि जानन्ति। अतः एतेषां तादृशानां महाभागानाम् अत्र स्वागतं वर्तते। ते अस्मान् उद्बोधयितुम् अत्र समुपस्थिताः सन्ति। तान् अहं सविनयं सश्रद्धं सभक्तिं समनुरुन्धे अस्मान् उद्बोधयन्तु। आचार्याः हरे कृष्ण शतपथी महाभागाः। धन्यवादाः सर्वेभ्यः नमो नमः। अद्य अस्माकं परमं सौभाग्यं यत् संस्कृतकाव्यवाङ्मयस्य काव्यिकधारामाश्रित्य या गवेषणा आसीत्, गवेषणा च प्रचलति, गवेषणायाः अग्रिमरूपरेखा कीदृशी भवेत् इति विषयवस्तु आधारीकृत्य व्यासश्री परिवार पक्षतः सम्प्रति पुनः 100 व्याख्यानानां परिकल्पना अस्माभिः कृता। एतत्तु अस्माकं कृते सर्वेषां संस्कृतज्ञानां कृते, संस्कृतछात्राणां, संस्कृत अनुसन्धातॄणां, संस्कृतविदुषां कृते महान् आनन्दस्य विषयः। इतः पूर्वम् अस्माकं ये शुभचिन्तकाः, मार्गदर्शकाः, विशिष्टाः आलङ्कारिकाः प्रमोदचंद्र मिश्र महोदयाः ते स्वकीय प्रास्ताविके अभिभाषणे एव उक्तवन्तः यत् काव्यानां कथम् अस्माकं समाजे भूमिका विद्यते, माघकवेः माघकाव्यस्य च किं वैशिष्ट्यम् अस्ति। वस्तुतः साम्प्रतिक समाजे सारस्वत जगति संस्कृत काव्यानां भूमिका अत्यंत गुरुत्वपूर्णा। संस्कृत काव्यानां यदि पर्यालोचनं वा अनुसन्धानं भवेत् तर्हि अहं चिन्तयामि साम्प्रतिक सारस्वत जगति एक नवजागरणयुगस्य एव सृष्टिर्भविष्यति। तदेव क्रमशः एव भवति। व्यासश्री परिवारस्य एतत् प्रसंगे महत्वपूर्णं योगदानम् अस्ति। सम्प्रति भारतीय भाषासु भवतु वा प्राच्य पाश्चात्य भाषासु भवतु, साहित्यस्य या सृष्टिर्भवति तस्यां सृष्टौ यदि संस्कृत काव्यानां चिन्ताधारायाः प्रवेशः भवेत् तर्हि तानि काव्यानि अधिक मनोरमणीयानि भवन्ति। एतत् अस्माभिः प्रमाणितम्। वाल्मीकेः रामायणम् आधारीकृत्य परवर्तिनि काले जानि काव्यानि विरचितानि, तुलसीदासस्य रामचरितमानसं भवतु वा अन्यानि जानि काव्यानि भवतु, तेषां काव्यानां किमपि स्वातन्त्र्यमेव विद्यते। तानि अपि काव्यानि आधारीकृत्य परवर्तिनि काले बहुषु भाषासु एव बहूनि काव्यानि, गद्यकाव्यानि भवतु, कथाकाव्यानि भवतु वा पद्यकाव्यानि भवतु विरचितानि। तथैव महाभारतस्य विषयवस्तु आधारीकृत्य रामायणं, महाभारतं, वेद, उपनिषत् इति अस्माकं सर्वेषां मौलिकशास्त्राणि भवन्ति। अतः अद्य अस्माकं यः विषयः अस्ति शिशुपालबद्ध महाकाव्यस्य गवेषणाधारा माघकाव्यस्य
माघ नामना एकमेव काव्यम जत काव्यम कवेः नामना एव नामितम जत काव्यस्य नाम अपि शिशुपालबद्धम। यथा अस्माकं भारतवर्षस्य सर्वश्रेष्ठं पवित्रतमं धाम भवति पुरुषोत्तम धाम, अत्र जः देवः विद्यते, जः भगवान् विद्यते, सः पुरुषोत्तमः। तस्य जत क्षेत्रम् अंगभूतं वपुर्भूतं जत क्षेत्रं तदपि पुरुषोत्तमम्। सर्वेषामपि क्षेत्राणां राजा श्री पुरुषोत्तमः, सर्वेषामपि देवानां राजा श्री पुरुषोत्तमः। अत्र कवेः नाम माघः, काव्यस्य नामोऽपि माघः, नामापि माघः। एतत् वैचित्र्यम्। माघस्य वैशिष्ट्यविषये प्रमोदचन्द्र मिश्र महोदयैः सूचना प्रदत्ता। अद्य ये आधारपुरुषरूपेण अत्र विराजमानाः सन्ति, अहं तु कथयिष्यामि। ते वासुदेव द्विवेदी महोदयाः वसुदेव सद्मनि श्रियःपति श्रीमती शासितुं जगज्जगन्निवासः एव उपस्थितः विद्यते। वसुदेव सद्मनि वासुदेवः एव विद्यते। स स्वयमेव जम् आधारीकृत्य इदं महाकाव्यं प्रचलति, प्रवर्तते, विरचितम्। सः स्वयमेव अद्य वसुदेव सद्मनि जगत्पतिः श्रियःपतिः जगन्निवासः वसुदेव सद्मनि अर्थात व्यास सद्मनि व्यासमण्डपे इति। यथा प्रमोदचन्द्र मिश्र महोदयैः उक्तं व्यासमण्डपम्, अहं कथयामि तदेव अस्माकं वसुदेव सद्म इति भवति। अतः भवतु, ते तु महान्तः विद्वांसः भवन्ति। प्रमोदचन्द्र मिश्र महोदयैः उक्तं माघे सन्ति त्रयो गुणाः, उपमायाः चातुर्यम्, अर्थगौरवस्य गाम्भीर्यं तथा पदलालित्यम्। एतत्त्रयं तु कविताकामिनीम् अत्यन्तम् एव किं करोति, तत्र कविताकामिन्याः सौन्दर्यं संवर्धयति। न केवलं बाह्यिकं सौन्दर्यम् अपि तु आत्मिकं सौन्दर्यम्। उपमालङ्कारमाध्यमेन यथा बाह्यिकसौन्दर्यस्य एव साधनं भवति, तथा आभ्यन्तरसौन्दर्यस्य अपि लावण्यस्य अपि। तेनैव प्रकारेण अर्थगौरवम्। यदि कालिदासस्य कवितायां केवलम् उपमायाः छट्टा अधिकरूपेण विद्यते, यदि भारवेः काव्ये किरातार्जुनीये यत् काव्यम् आधारीकृत्य गवेषणाधारा प्रसंगे इतः पूर्वमस्माभिः विस्तृततया आलोचनं कृतं, तत्र यदि अर्थगौरवस्य सौरभं विद्यते, दण्डिनः यदि पदलालित्यं विद्यते, तर्हि एतत् त्रयमेव सम्मिलितं व्यष्टिरूप समष्टिरूपेण अस्माकं शिशुपालबद्धे एव विद्यते। अत्र उपमायाः छटा, उपमा नाम अत्र एकः अलङ्कारः। सांकेतिकरूपेण सर्वेषाम् अलङ्काराणाम् अपि ग्रहणम् अस्माभिः कर्तुं शक्यते। शिशुपालबद्धे सर्वे अलङ्काराः विद्यन्ते। शिशुपालबद्धे यत् अर्थगौरवम् अस्ति, तथा अर्थगौरवमपि अभूतपूर्वम्। यत् पदलालित्यम् अस्ति, नवपलाशपलाशवनं पुरस्फुटपरागपरागतपङ्कजम् मृदुलतान्तलतान्तमलोकयत् ससुरभिं सुरभिं सुमधुकरे। काव्ये एतत् त्रयमेव आवश्यकं भवति। तदर्थं मया उक्तं, यदि साम्प्रतिकसाहित्यजगति शिशुपालबद्धस्य उपरि पुङ्खानुपुङ्खरूपेण आलोचनं भवेत्, तर्हि कवीनां किं काव्यरचना प्रसंगे मौलिकं कर्तव्यं तदेव ते बुद्धुं समर्थाः भविष्यन्ति। बहवः एव अनुसन्धातारः शिशुपालबद्धम् आधारीकृत्य अनुसन्धानं कृतवन्तः। विशेषतया शिशुपालबद्ध किरातार्जुनीयोः तुलनात्मकम् अध्ययनं तद्विषये विगत व्याख्याने अस्माभिः श्रुतम्। कालिदासेन सार्धमपि एवं भूतस्य कवेः तुलनात्मकम् अध्ययनं नैषध तत्र श्रीहर्षेण सार्धमपि एवं भूतस्य कवेः तुलनात्मकम् अध्ययनं। समाजे सांस्कृतिक जागरणार्थम् एवं भूतानां काव्यानां का भूमिका विद्यते तद्विषये सामाजिक परिवर्तनार्थं, सकारात्मक परिवर्तनार्थं, नीतिशिक्षा प्रदानार्थं शिशुपालबद्धस्य का आवश्यकता विद्यते
तदि आनंद प्रदानार्थम शिशुपालबद्धस्य का आवश्यकता विद्यते, कथम तत्र गंभीरता विद्यते, सरलता विद्यते, मधुरता विद्यते, तत् सर्वम् आधारीकृत्य ऐतिहासिक दृष्ट्या शिशुपालबद्धस्य विशेषत्वं बहवः शोध प्रबन्धः अस्माभिः विरचिताः। अतः तत् सर्वम् अद्य स्वयं वसुदेव सद्मनि स्थित्वा श्रियःपति श्रीमती शासितुं जगन्निवासः वासुदेवः विवेदी स्वकीयं भाषणमेव प्रदास्यति। राञ्ची तस्य श्यामाप्रसाद मुखर्जी विश्वविद्यालयस्य ते अध्यापकाः सन्ति, अतीव विद्वांसः। तेभ्यः अहं व्यासश्रीपरिवारपक्षतः कृतज्ञतां निवेदयामि। तेभ्यः अपि शुभकामनाः अस्माभिः निवेद्यन्ते। अस्माकम् अनुरोधानुसारेण ते अद्य उपस्थिताः सन्तः यद् उद्बोधनं प्रदास्यन्ति तद् उद्बोधनम् अत्र ये युक्ताः प्रायशः 70 अस्माकं श्रोतारः युक्ताः। ते न केवलं युक्ताः, ये युक्ताः ते संयुक्ताः, पुनः अयुक्ताः अपि अत्र विद्यन्ते। ते तु युक्ताः न सन्तः अपि अस्मान् शृण्वन्ति। युक्ताः अयुक्ताः वियुक्ताः अपि तेपि चिन्तयन्ति अत्र व्यासमण्डपे किं किं व्याख्यानं भवति, अनन्तरवर्तिनि काले एव यूट्यूब द्वारा शृण्वन्ति। अतः अहं कथयामि केवलं 70 श्रोतारः अत्र युक्ताः, किन्तु अस्माभिः सार्धं न केवलम् अनुसन्धातारः, विद्यार्थिनः, अध्यापकाः, विद्वांसः युक्ताः भवन्ति। केचन युक्ताः भवन्ति, केचन संयुक्ताः भवन्ति, केचन अयुक्ताः भवन्ति, केचन वियुक्ताः भवन्ति। सर्वे अस्माभिः सार्धमेव सन्ति, विद्यन्ते। तेभ्यः सर्वेभ्यः अहं पुनरेकवारं साधुवादं निवेदयामि। ये ज्येष्ठाः तेषां कृते बहवः ज्येष्ठाः विद्वांसः प्रतिरविवासरमत्र योगदानं कृत्वा काव्यशास्त्रविनोदेन कालो गच्छति धीमताम्। तेषां कालः काव्यशास्त्रविनोदेन एव गच्छति। महान् आनन्दस्य विषयः। तेभ्यः प्रणामाञ्जलिः विनिवेद्यते। ये अस्माकं तरुणाः, प्रवीणाः, अध्यापकाः, अनुसन्धातारः विद्यन्ते, छात्राः अपि विद्यन्ते, विद्यार्थिनः विद्यन्ते, तेभ्यः सर्वेभ्यः शुभकामनाः, शुभाशीर्वादाः सर्वदा अस्माकं विद्यन्ते। भगवान् श्रीनिवासः श्रियःपतिः श्रीमती शासितुं जगन्निवासो वसुदेव सद्मनि सर्वेषामेव मङ्गलं वितनोतु। अत्र शिशुपालबद्ध महाकाव्यस्य गवेषणा प्रसंगे या धारा प्रचलिता आसीत् भवति, या धारा अपि अग्रगामिनी दृश्यते, तद् विषये आलोचनं वा पर्यालोचनं श्रुत्वा सर्वे विद्वांसः भवन्तु, समृद्धाः भवन्तु, भगवतः आशीर्वादः सर्वेषां परिभवतु इति उक्त्वा पुनरेकवारं सर्वेभ्यः मम शुभकामनाः, शुभाशीर्वादं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्कारः। अस्मान् सर्वान् अत्र बोधितवद्भ्यः आचार्येभ्यः, विद्वत्कुलालङ्कार संभार संभावितेभ्यः, नैकविरुद्ध विभूषितेभ्यः, वैदुष्य निकसीकृत साहित्य शास्त्र शैमुषी नदीष्णेभ्यः सादरभरम् अभिवन्दनपूर्वकम् अहं कृतवेदित्वं समर्पये। अयं च कालः वर्तते, अस्माकं संस्कृतस्य कश्चन संक्रमणकालः वर्तते। अमृतमहोत्सवं वयम् इदानीं सर्वत्रापि देशे वयम् इदानीम् आचरामः। तदेव अङ्गीकृत्य, तदेव लक्ष्यीकृत्य, तदेव च आलक्ष्य अयं कार्यक्रमः व्यासश्री परिवारद्वारा समनुष्ठीयते इति महान् अस्माकम् अत्र हर्षः वर्तते हृदि। तदर्थम् अत्र व्याख्यानमालायाः अस्मिन्नेव पुण्ये कार्यक्रमे अस्मिन् पर्याये अत्र समवेताः सन्ति
मुख्य वक्तृरूपेण डॉक्टर धनंजय वासुदेव द्विवेदी महाभागाः। एते वस्तुतः धनंजयः अत्र वर्तते नाम्नि वासुदेवश्च अत्र वर्तते। यत्र धनंजय वासुदेवयोः द्वयोः संगमः भवति तत्र तु महान् कश्चन आनन्दः, महान् कश्चन समानन्दः, महान् कश्चन हर्षः समजनि समभवति। महान् कश्चन हर्षः भवत्येव, नास्ति अत्र मनागपि शङ्काकलङ्कः। पुनश्च एते महाभागाः डॉक्टर श्यामा प्रसाद मुखर्जी विश्वविद्यालये, रांचीस्थ विश्वविद्यालये संस्कृत विभागाध्यक्षाः वर्तन्ते। एतेषां विषये बहु किमपि वक्तव्यम् अस्ति, तद् अहं वदामि। एते पूर्वं हिंदुस्तान टाइम्स मध्ये संवाददाता रूपेण कार्यम् अकुर्वन्। एतेषाम् आहत्य 4 पुस्तकानि सन्ति। चतुर्णां पुस्तकानाम् एभिर्महाभागैः सम्पादनं तत्र विहितमस्ति। एतेषां महाभागानां निर्देशने शोधपरियोजनाः प्रचलन्त्यः सन्ति। पुनश्च सर्वश्रेष्ठ पुरस्कार यः वर्तते अस्माकं भारतदेशस्य, यः श्रेष्ठः सर्वश्रेष्ठश्च पुरस्कारः वर्तते, सः वर्तते महर्षि बादरायण व्यास सम्माननम्। महर्षि बादरायण सम्माननम् अपि एभिर्महाभागैः लब्धमस्ति। पुनश्च अखिल भारतीय संस्कृत लघुकथा पुरस्कारः अपि एभिर्महाभागैः अत्र प्राप्तः वर्तते इति महान् कश्चन अस्माकं कृते मोदाय वर्तते। एतेषां महाभागानाम् अत्र सादरम् अभिनन्दनं, स्वागतम्, अभिवन्दनं च वर्तते। अहं सविनयं समनुरुन्धे आचार्य चरणान् डॉक्टर धनंजय वासुदेव द्विवेद महाभागान् अत्र अस्मान् उद्बोधयितुम्। एतेषां विषयः वर्तते शिशुपालवधे गवेषणाधारा। वस्तुतः शिशुपालवधम् अस्ति महनीयं किञ्चित् महाकाव्यम्। अत्र प्रभावकचरिते उल्लिखितम् अस्ति माघविषये। श्रीमाघोस्तागधीः श्लाघ्यः प्रशस्यः कस्य नाभवत् चित्तजाड्यहरा यस्य काव्य गंगोर्मि विप्रुषः। अतः अत्र समुपस्थिताः सन्ति धनंजय द्विवेदी, वासुदेव द्विवेदी महाभागाः। कृपया अत्र अस्मान् उद्बोधयितुं समागच्छन्तु। आचार्यः धनंजय वासुदेव द्विवेदी महाभागाः। यस्यांके च विभाति भूधरसुता देवापगामस्तके भाले बालविधुरगले च गरलम् यस्योरसि व्यालराट् सोऽयं भूतिविभूषणः सुरवरः सर्वाधिपः सर्वदा शर्वः सर्वगतः शिवः शशिनिभः श्रीशङ्करः पातु माम्। व्यासश्री परिवार प्रायोजितस्य शतकाव्य व्याख्यानस्य श्रृंखलायाम् अद्यायोजितस्य समारोहस्य सभापतित्वं निर्वहन्तः विविध शास्त्र निष्णाताः श्रद्धेयाः आचार्याः हरे कृष्ण शतपथी महाभागाः विद्वन्मण्डली मण्डनाः सम्मान्याः आचार्याः प्रमोद चंद्र मिश्र महाभागाः सुरभारती समाराधनैक व्रताः समारोहस्यास्य समन्वयकाः श्रीमन्तः डॉक्टर बुद्धेश्वर सडंगी महाभागाः कार्यक्रमस्यास्य संयोजकत्वं निर्वहन्तः
सुर भारती ज्ञान विज्ञान दक्षाः मान्याः रंगतंत्रेण संबद्धाः संस्कृतानुरागिणः सुधियः श्रोतृवर्याः भवद्भ्यः सर्वेभ्यो भूरिशः नमस्कारान् समर्पयामि। मत्कृते महत् सौभाग्यस्य क्षणमिदं यदस्यां वैदुष्याभावि विभूषितायां संसदि शिशुपालवधे गवेषणाधारा इत्यवलम्ब्य किञ्चित् वक्तुं मह्यम् अवसरः प्रदत्तः। सृष्टिकर्ता प्रजापतिरिव काव्य संसार रचयिता कविः नव नवोन्मेषशालिनी लोकोत्तर शक्ति संपन्नो भवति। यथा ब्रह्मणः अनंत सृष्टेरध्ययनं ज्ञानं वा असंभवं तथैव अनंत काव्य जगतो अवगाहनम्। सचेतसां प्राणवन्ताम् अंतःकरणे क्षणे क्षणे जायमानानां भावानां निरीक्षणे अभिव्यञ्जने च यस्य कवेः भारती रमते स एव वास्तविकः सुकविः इति मन्यन्ते सारस्वताः। बाह्य सौन्दर्यापेक्षया अंतः सौन्दर्य वर्णन चातुरी कवेः कवित्वं संसूचयति। नातिदूरात् रमणीयतायाः साक्षात् कर्तारो मनीषिणो महाकवीनां पदे प्रतिष्ठिताः। सुरभारती महाकाव्य परंपरा सुसमृद्धा वर्तते, यस्याक्षये कोशे कालिदास भारवी माघ श्रीहर्षादीनाम् अमूल्यानि कृतिरत्नानि विराजन्ते। गिरवाण गिरः प्रगाढ पाण्डित्य पूर्णेषु विपुल वैदुष्य समन्वितेषु चमत्कारिषु महाकाव्येषु बृहत्त्रयीपदस्थानि त्रीणि महाकाव्यानि महत्वपूर्णानि वर्तन्ते। सत्सु बहुषु एषु महाकाव्येषु महाकवेः माघस्य काव्यं सकल गुण गणान्वितं मन्यते इति विपश्चिद्भिः समीक्ष्य माघे सन्ति त्रयो गुणाः इत्येवं भणितम्। सप्तम शताब्द्याः उत्तरार्धे आविर्भूतः महाकविरयं माघः स्वकीय शैल्येन सूर्यस्वरूपं भारवीं निस्तेजस्त्वं नीतवान् इति नात्र विसंवादः कश्चित्। तन्नैपुण्यम् अभिलक्ष्य एतदुक्तं भवति तावत् भारवे भाति यावन् माघस्य नोदयः। वस्तुतः काव्यसृष्टौ बहुविधानि नाटकानि, गद्यकाव्यानि, खण्डकाव्यानि, महाकाव्यानि, ऐतिहासिककाव्यानि, चम्पूकाव्यानि, अन्यान्यविध काव्यानि च विद्यन्ते। तापत्रये संसारेऽस्मिन् मानव जीवनावधिः सीमितः क्लेशाक्रान्तश्च। अतो नीरक्षीर विवेकी हंस इव गुणाकांक्षी सारग्राही च सदहृदयो विद्वान् स्वरुच्यनुसारं स्वाभिष्टचयनं करोति। तत्पूर्तये च यावज्जीवं सर्वविधचेष्टां च विदधाति। आंग्ल साहित्य समालोचकस्य बेकन महोदयस्य कथनमिदम् अत्यन्तं समीचीनं प्रतिभाति यत् कतिपय ग्रन्थाः केवलम् अवलोकनार्थं विद्यन्ते, अन्ये केवलं पठनार्थं। विरला एव ग्रन्थाः पठनार्हाः, मननार्हाः, आत्मसात् करणीयाश्च भवन्ति। कस्यचित् सहृदय शिरोमणेः इयम् उक्तिः समीचीना आसते। मेघे माघे गतं वयः कथनस्य तात्पर्यमस्ति कृत्स्नं मम जीवनं काव्यद्वयस्य अध्ययने तद्रसास्वादे च व्यतीतम्। इमे काव्यैस्तः कविता कामिन्याः विलासस्य कल्पान्तिस्थायिनः कविकुलगुरु कालिदासस्य विश्रुतं मेघदूतं खण्डकाव्यम्। सत् काव्यरचना निपुणस्य विविध शास्त्र विशारदस्य काव्यकला मरमज्ञस्य रस्य सिद्धस्य महाकवेः माघस्य च माघकाव्यं
किम वा शिशुपाल वध महाकाव्यम। काव्य रस मर्मज्ञस्य सहृदयस्य दृष्टौ इमे द्वे काव्ये परमाह्लाद जनके लोकोत्तर संतुष्टि प्रदायके च स्तः। साम्प्रतम् अस्माभिः शिशुपाल वधस्य महाकाव्यस्य वैशिष्ट्यानि निरूपणीयानि सन्ति। श्रीमाघ कीर्ति कल्प लतिकायाः समाश्रयीभूतं शिशुपाल वधाख्यम् एकमेव महाकाव्यं विराजते। महाभारतात् शिशुपाल वधाख्यां कथां गृहीत्वा स्वकल्पना कौशलेन वैदुष्येन विभूषितं महाकाव्यमिदं कवित्व कौशलस्य चूडान्तं निदर्शनं गण्यते। महाभारतस्य सभा पर्वणः 33 अध्यायात् 45 पर्यन्तं 13 अध्यायेषु शिशुपालवधस्य कथा उपलभ्यते। इयं कथा श्रीमद्भागवते अपि दशमस्कन्धे सूक्ष्मरूपेण वर्तते। ततः कथाम् अवलम्ब्य कविरसौ नैसर्गिक प्रतिभया विलक्षण कल्पना शक्त्या च शिशुपाल वध महाकाव्यं व्यरिरचत्। अस्य 20 सर्गात्मकस्य शिशुपाल वध महाकाव्यस्य रचना तु महाकवि माघेन महाभारतीयां कथामाश्रित्य विहिता। अनेके श्लोकास्तु प्रायः महाभारतस्य श्लोकैः समम् एव दृश्यन्ते। अत्र महाभारतापेक्षया महाकाव्योपयोगिनः अनेके विषयाः वर्णिताः। 3 सर्गात् 13 सर्गं यावत् भगवतः श्रीकृष्णस्य ऐश्वर्य प्रस्थान वनविहार जलक्रीडा रैवतक पर्वत संध्या प्रातः प्रकृत्यादि विषयाणां वर्णनानन्तरं महाराज युधिष्ठिरस्य राजसूय यज्ञे श्रीकृष्णस्य आगमनं वर्णितम्। एतेन ज्ञायते यत् अस्य महाकाव्यस्य आधारः महाभारतीया कथा एव, किन्तु शिशुपालस्य वधमित्यादिषु स्थलेषु कुत्रचित् महाकवेः मौलिकचिन्तनेन कथाभेदोऽपि दृश्यते। महाकवि माघेन प्रणीतस्य शिशुपाल वध महाकाव्यस्य ऐतिहासिकं वृत्तम् अस्ति। पाण्डवाः प्रथम वनवास दिवसावधिं प्रपूर्य इंद्रप्रस्थनगरीं समधिकृतवन्त आसन्। भगवतः श्रीकृष्णस्य कृपया अर्जुन भीम नकुल सहदेवेन पराक्रमेण च धर्मराज युधिष्ठिरेण समग्रम् अपि जम्बूद्वीपं विजित्य विपुलं धनम् एकस्थीकृतम्। एवं अतुल साम्राज्यं विपुलं वैभवं चाप्य युधिष्ठिरो राजसूययज्ञं कर्तुम् ऐच्छत्। प्रायः समग्रस्य जम्बूद्वीपस्य भगवतः श्रीकृष्णस्य अनुयायिनो विरोधिनश्च राजानो यज्ञे अस्मिन्नामन्त्रिता आसन्। यज्ञेऽस्मिन् भगवान् श्रीकृष्णः सर्वकर्मद्रष्टा आसीत्। सर्वेऽपि राजानो यज्ञकार्येषु योग्यतानुसारं भागं गृह्णन्ति स्म। ऐतिहासिकोऽयं यज्ञ आसीत्। अतीव महत् सज्जया यज्ञः सुसम्पन्नः। याज्ञिकाः ब्राह्मणाः दक्षिणादिना सत्कृताः। ततः सदस्य पूजायाः अवसरः समुपस्थितः। शास्त्रानुसारेण यज्ञसमाप्तौ गुणवते अर्घ्यप्रदानस्य नियमोऽस्ति। प्रतिष्ठेयं कस्मै प्रदेया विषयेऽस्मिन् पप्रच्छ युधिष्ठिरो भीष्मम्। शास्त्रानुसारं षडङ्गवेदाध्ययनाध्ययनपरतो ब्राह्मण स्नातकः गुरुः बन्धुः जामाता राजा ऋत्विक् याज्ञिकश्चैते 6 सदस्याः पूजनार्हाः भवन्ति।
यदि कश्चन सर्वगुण संपन्नः स्यात् तर्हि सोऽपि पूजनार्हो भवति। प्रतिष्ठायै भगवान् श्रीकृष्ण एव महत्तमम् इत्युद्घोषितवान्। युधिष्ठिरश्च भगवन्तं श्रीकृष्णमेव पूजयामास। शिशुपालो भगवतः श्रीकृष्णस्येदं सम्मानं द्रष्टुं नाशकत्। सः क्रोधाविष्टः सञ्जातः। धर्मराजं युधिष्ठिरं च निन्दित्वा भगवतः श्रीकृष्णस्योपरि नानाविधान् आक्षेपान् कर्तुं प्रवृत्तः। भगवान् श्रीकृष्णः मौनावलम्बितः सन् मनसैव शिशुपालस्य अपराधान् गणयति स्म। भीष्मः शिशुपालस्येदं धृष्टार्थ्यं सोढुं नासकत्। तन्मुखाच्च भगवतः श्रीकृष्णस्य निन्दां श्रुत्वा सः क्षुब्धः सञ्जातः। तेनोक्तम्, अद्य मया विहिता भगवतः श्रीकृष्णस्य पूजा न यस्मै रोचते स धनुर्धारयेत्। इत्युक्ते भीष्मे शिशुपालसमर्थकाः राजानो यज्ञमण्डपात् बहिर्गन्तुर्मुद्यता बभूवुः। शिशुपालः पुनः कठोराणि वचांसि उवाच। तत्स्थानाच्च निःसृत्य भगवन्तं श्रीकृष्णं युद्धार्थम् आहूय चमूहसज्जां कर्तुम् आरेभे। पाण्डवास्तत्पक्षिणः च राजानः शान्ताः आसन्। चमूसज्जां विधाय शिशुपालेन राजसभायां स्वकीयो दूतः प्रेषितः। सः दूतः श्लिष्टशब्दैः भगवन्तं श्रीकृष्णं निन्दयामास। भगवतः श्रीकृष्णस्य प्रेरणया सात्यकिः तस्याक्षेपणाम् उचित उत्तरं प्रादात्। तथापि सो अनेकान्य आपत्तिजनकानि वचांसि अकथयत्। अनेन भगवान् कृष्णस्तत्समर्थकाः राजानश्च अत्यन्तं क्रुद्धाः सञ्जाताः। अन्ते च युद्धः प्रारब्ध एव। शिशुपालस्य सम्पूर्णापि चमुर्नष्टा। चम्वां विनष्टायां सः स्वयं भगवता श्रीकृष्णेन साकं युद्धुम् आरेभे। युध्यमानः सः श्रान्तो भूत्वा कठोराणि वचांस्यवदत्। ततः शतसंख्यकेषु अपराधेषु पूर्णेषु तत्वधेधिकं विलम्बम् अनुचितं मत्वा भगवान् श्रीकृष्णः सुदर्शनचक्रेण शिशुपालस्य शिरश्चिच्छेद। अस्मिन्नेव समये तस्य शरीराद् एकः तेजः समूहो निःसृत्य भगवतः श्रीकृष्णस्य शरीरे अन्तर्हितः। सर्वे चानया घटनया विस्मिताः बभूवुः। सर्वत्रैव प्रतिबिम्बितं प्रतिभासते। कतिपय पक्षेषु माघो भारविनाशः साम्यं बिभर्ति, कतिपय पक्षे वैषम्यम् अपि। उभेऽपि काव्ये श्रियः इति पदेन आरभेते। उभयोः एव आरम्भे राजनीति वर्णितास्ति। उभयोरेव चतुर्सर्गो नानावृत्तमयः। उभेऽपि शब्दचित्रकाव्यं प्राथम्येन प्रस्तुतः। प्रथमे 15तमे सर्गे, द्वितीये 19तमे सर्गे। किन्तु प्रथमं शिवमहिमवर्णनपरं, द्वितीयं तु कृष्णकथा सम्बद्धम्। प्रथमे प्रतिसर्गान्ते लक्ष्मी शब्दस्य प्रयोगो, द्वितीये श्रीशब्दस्य। प्रथमे हिमालय वर्णनाय यमकं प्रयुनक्ति, द्वितीयं रैवतक वर्णनाय। प्रथमे व्यासस्य भूमिकां, द्वितीये नारदः पूरयति। इदमपि विश्वस्यते यत् भावाभिव्यक्तौ पाणित्यप्रदर्शने च माघो भारविम् अतिशेते, तथैव छन्दयोजनानां चित्रालङ्कारप्रयोगे च। आद्यो हि विवेचको अपरो समीक्षकः। प्रथमे ओजो भूयस्त्वं, द्वितीये तु माधुर्य प्राचुर्यम्। आद्यः निपुणः कलाकारो, द्वितीयस्तु दक्ष चित्रकारः।
प्रथमे या सुकुमारता सा द्वितीये प्रौढ़ता मा वहति। आद्ये काव्यवनिता आसन्न यौवना द्वितीये तु प्राप्त यौवना दृश्यत इति। माघाय हि अलंकृत काव्य परंपरा भारवितः प्राप्ता आसीत् आद्या शास्त्रा साधु निरवाहयत्। तस्य प्रत्येकं वर्णनम् अलंकृत भाषायामेव लभ्यते। सः यद्यपि इतिवृत्त निर्वाहे स्खलते यत्र कुत्र तु प्राकरणिक वर्णनस्य मूल कथया सह नास्ति कोऽपि संबंधस्तथापि वर्णना चातुर्या स निष्प्रयोजनान् अपि विषयान् प्रयोजन संबद्धान् इव करोति। वस्तुतः चतुर्थ सर्गादारभ्य त्रयोदश सर्ग पर्यन्तो विषयो मूल कथया सह नितान्तम् एव असंबद्धः। इतिवृत्तेन सह तु प्रथम द्वितीय चतुर्दश विंशति सर्गाः एव संबद्धाः। वीररसाप्लाविते इतिवृत्ते गौणेन शृंगार वर्णनेन काव्यस्य कलेवर वृद्धिरेव भवति नान्यत्। वस्तुतस्तु अंगीभूतेन शृंगारेण अंगभूतो वीर उद्वेजित इव दृश्यते तत्र। यदा कदा तस्य प्रकृति चित्रणमपि कृत्रिम अलंकार भाराक्षिप्तम इव दृश्यते। तस्य प्रकृति चित्रणम उद्दीपन रूपेणैव कृतं दृश्यते। किंतु ग्राम्य जीवन चित्रणं तु नितान्तं स्वाभाविकम् अपि दृश्यते। तस्य वर्णन सौन्दर्यं चमत्कार विधानं च चरमोत्कर्षतां स्पृशति। महाकवि माघः एकेन महाकाव्येन यादृशीं प्रसिद्धिम् अवाप तादृशी प्रसिद्धिः केनापि अपरेण महाकविना न संप्राप्ता। शिशुपालवधं महाकाव्यं लोकप्रसिद्धम्। काव्यस्य वैशिष्ट्यं दृष्ट्वा प्रशंसकैः प्रतिपादितम् अस्ति यत् काव्येषु माघः ह्लादैकमये अपारे काव्यसंसारे लोकोत्तर वर्णना निपुणस्य महाकवेः माघस्य स्थानं महत्त्वं चान्यतमं विद्यते। भारविः स्वकीये किरातार्जुनीये महाकाव्ये कलायाः यत् उज्ज्वलं रूपं दर्शयामास, माघः स्वकीये शिशुपालवधे काव्ये तस्याः रूपं ततोप्यज्ज्वलतरं प्रकाशयामास। यद्यपि श्रीहर्षे कलाकलन नैपुणी चरमोत्कर्ष निवासिनी दृश्यते, तत्र भाव विभावन चातुरी च विपश्चिन्न मनस्तोषिणी परिलक्ष्यते। परं माघ एतयोः उभयोरपि क्षेत्रयोः क्वचित् क्वचित् श्रीहर्षमपि अतिक्रममाणः पर्यवलोक्यते। विपुल लोक शास्त्र काव्याद्यवेक्षणात् अस्य काव्यशक्तिः किं वा प्रतिभा काव्य सर्जने अपूर्वा। अस्य महाकाव्यं शिशुपालवधं माघकाव्यं वा अलंकृत काव्य शैल्याः चूडान्त निदर्शनम् अस्ति। परिष्कृत पदविन्यासस्य अभिनन्दनीयोऽयं क्रान्तदर्शी कविः। माघः कविः कविरेव न बभूव, स प्रकाण्ड पाण्डित्य पेशलो अखिल शास्त्र पार दृष्ट्वा मेधावान विद्वान अपि आसीत्। विश्वविश्रुतं महाकाव्यमिदं पर्यालोच्य इदं प्रतिभाति यत् सरल शब्दैः काव्य पदार्थ निरूपणं महनीय काव्यस्य निकषः नास्ति, अपितु वक्रोक्ति मंडितः विविधालंकारैः विभूषितः पदविन्यास एव माघस्य दृष्टौ शतकाव्यस्य मानदण्डः। सूक्ति संग्रहेषु महाकवि माघ नाम्ना श्लोकाः लभ्यन्ते ये शिशुपालवधाख्ये महाकाव्ये न वर्तन्ते। येनानुमीयते यत् महाकविः माघो अन्यान्यपि काव्यानि लिलेख यानि सम्प्रति नोपलभ्यते। तस्य कतिपय श्लोकाः बुभुक्षितैः व्याकरणं न भुज्यते, पिपासितैः काव्यरसो न पीयते, न विद्यया केनचित् धृतं कुलं हिरण्यमेवार्जय निष्फलाः कलाः। पुनश्च अर्थाः न सन्ति न च मुञ्चति मां दुराशा,
त्यागान्न संकुचति दुर्ललितं मनो मे याच्यान लाघवकरी स्ववधे च पापं प्राणाः स्वयं व्रजत किं नु विलम्। सुविदितम् एव एतत् संस्कृत साहित्ये महाकवि माघः खल्वत्यन्तं भासुरं रत्नम्। अस्य हि नवाभिनव पद विन्यास विलासो नितराम् उद्दात्त शैलीम् अनुशेते। असाधारणम् अलङ्कारपूर्णं वर्णनं भावगम्भीर्यं च पदे पदे कविरस्य काव्यकलायाः उत्कर्षम् उद्घोषयति। सर्गे सर्गे अनेकानि पद्यानि वर्णन सौन्दर्येण भावसौष्ठवेन विचारगाम्भीर्येण चाद्वितीयं भावम् उपस्थापयन्ति। चरित्रचित्रण धुरन्धराणां प्रकृतिपर्यवेक्षण विचक्षणानां गणना प्रसंगे तु माघस्य तुलां नाधिरोहति कोऽपि। कविनानेन कृतं वर्णनं सर्वेषामेव पाठकानां हृदयानि आवर्जयति। संस्कृत साहित्ये भावपक्षेण सह कलापक्षश्च कवित्वेन सह वैदुष्यस्य हृदयेन सह मस्तिष्कस्य सामञ्जस्यं विधाय या कविता धारा भारवीणा प्रवाहिता तस्या सुषमा श्रीमाघे दृग्गोचरतां मेति। महाकवेः कालिदासस्य भावना भागरथ्या कविरवेह भारवेह कला कलिनन्दिन्याः भट्टेः वैदुष्य पूर्ण सरस्वत्याः सनाथितं तीर्थराजमिव कविराजं श्रीमाघं समासाद्य सहृदयस्य रसावगाहनेन कृतार्थता नैसर्गिकी राजते। माघोऽयं गुर्जर प्रान्तान्तर्गत मालव प्रदेश वास्तव्यः आसीत्। अस्य पितामहश्च सुप्रभदेवः, पिता च दत्तकः, माता ब्राह्मी, पितृव्यश्च शुभङ्कर आसीत्। महाकवेरस्य जनको दत्तको परमविद्वान् वदान्यश्च बभूव। माघस्य रचना संसारः विविध विषय निरूपण दृष्ट्या अतिविस्तृतः। परमयं महाकविः शिशुपालवधाख्यं महाग्रन्थं विरचत्। संस्कृत साहित्ये महाकवि माघः सर्वतंत्र स्वतंत्र व्यक्त संपन्नो कविरस्ति। युधिष्ठिरस्य राजसूय यज्ञे श्रीकृष्णेन चेदिनरेशस्य शिशुपालस्य वधमाश्रित्य महाकाव्यमिदं विरचितवान् महाकविर्माघः। शिशुपालवधस्य प्रथमे सर्गे नारदागमनं श्रीकृष्णेन तदादरः, नारदेन शिशुपालवधाय प्रोत्साहनं शक्रसन्देशकथनं। द्वितीये कृष्ण बलरामोद्धवानां गुप्तमन्त्रणा उद्धव परामर्शानुसारेण युधिष्ठिरस्य यज्ञे गमनाय निर्णयः। तृतीये श्रीकृष्णस्य प्रस्थानं द्वारकासेना समुद्रादीनां वर्णनं। चतुर्थे रैवतक पर्वत वर्णनं। पंचमे च सैन्य शिविर वर्णनं। षष्ठे षट् ऋतु वर्णनं। सप्तमे वनविहार वर्णनं। अष्टमे चलक्रीडा वर्णनं। नवमे सायं चंद्रोदय श्रृंगार विधा निर्वर्णनं। दशमे दान गोष्ठी रात्रि क्रीडा वर्णनं। नवमे सायं चंद्रोदय श्रृंगार विधादि वर्णनं। दशमे दान गोष्ठी रात्रि क्रीडा वर्णनं। एकादशे प्रभात वर्णनं। द्वादशे प्रस्थान वर्णनं यमुना वर्णनं च। त्रयोदशे कृष्ण पांडव समागमः। श्रीकृष्णस्य नगर प्रवेश वर्णनं च। चतुर्दशे राजसूय यज्ञ क्रमः। श्रीकृष्णस्य अग्रपूजा भीष्मेण तस्य स्तवनं च। पंचदशे शिशुपालध क्रोधो युद्धाय सन्नद्धता च राज्ञाम्। षोडशे दूत संवादः। सप्तदशे युद्ध प्रयाणम्। अष्टदशे युद्धवर्णनम्। एकोनविंशे युद्धवर्णनम् चित्रालंकार योजना च। विंशे शिशुपालस्य वधः इति प्रतिसर्ग कथासारः। शिशुपालवधस्य कथायाः व्याजेन माघेन अस्मिन् ग्रन्थे विविधाः विषयाः निरूपितः। अस्मिन् महाकाव्ये प्रकृतेः सौन्दर्यं, राजनीतिः, अलङ्काराः,
साहित्य चातुरी जीवन दर्शनम व्याकरणम संगीत शास्त्रम च निरूप्यन्ते माघेन महाकविना। अस्य महाकवेः शिशुपाल वधाभिधानं महाकाव्यं सहृदयानां कृते तेषां शब्द संदोहानां ज्ञानानां परीक्षकः वर्तते। महाकवेः माघस्य भावपक्षापेक्षया कलापक्षः प्रशस्यतरः। यद्यपि भावपक्षस्यापि मनोज्ञत्वं हृद्यत्वं च पदे पदे अवलोक्यते, तथापि नात्र कस्यापि सुधियो विप्रतिपत्तिः यन्माघः कलापक्षाश्रयणे कवीन् अन्यान् अतिशेते। क्वचित् अलङ्कार प्रयोगः, विशेषतश्चित्रालङ्कार प्रयोगः, क्वचित् व्याकरण नैपुण्य प्रदर्शनम्, क्वचित् छन्दो रचना दक्षतोपयोगः, क्वचित् यमालङ्काराणां प्रयोग बाहुल्यं, क्वचित् कोमल कांत पदावल्याः संधानं, क्वचित् शास्त्रीय पाठव प्रदर्शनं तस्य कलात्मकं रुचेः परिचयकानि सन्ति। माघकाव्ये शिशुपालवधे प्रौढ पाण्डित्यस्य परं प्रकर्षो पदे पदे विलोक्यते। वस्तुतः महाकवि माघे प्रतिभा वैदिश्योः मणिकाञ्चन संयोगः। लोकोत्तर प्रतिभा संपन्नो विश्वविख्यातो महाकवि माघः न केवलम् आशुकविरेवासीत् अपितु वेद वेदाङ्गस्य तत्त्ववेत्तासीत्। कविरयं न केवलं काव्यशास्त्रस्यैव मर्मज्ञः अपितु व्याकरणशास्त्रस्य, राजनीतेः, अर्थशास्त्रस्य, धर्मशास्त्रस्य, कामशास्त्रस्य, दर्शनशास्त्रस्य, ज्योतिषशास्त्रस्य, संगीतशास्त्रस्य, पाकशास्त्रस्य, हस्तिविद्यायाः, अश्वशास्त्रस्य, श्रुतिसाहित्यस्य, पुराणादीनां तत्त्वद्रष्टा अनुपमो मनीषी। अस्य विलक्षण चमत्कारजनकं पाण्डित्यं प्रेक्षं प्रेक्षावन्तोस्य कवित्वं भूयिष्ठं प्रशंसन्ति। अस्य प्रकाण्ड वैदुष्यस्य ज्ञानं शिशुपालवधस्य महाकाव्यस्य अवगाहनेन भवत्येव। अयं कविः भागवत कविः, शास्त्र कविः, आशु कविः, पाण्डित्य प्रिय कविश्च। अस्य महाकाव्यं नूनं विद्वज्जन प्रीतये विद्वज्जन प्रियं चासते। अतएव उच्यते समीक्षकैः अनेकैः, किं तु मुरारीपद चिन्ता चेत् तदा माघे रतिं कुरु। पुनः तावत् भारवे भाति यावन माघस्य नोदयः। पुनः काव्येषु माघः कवि कालिदासः। व्याकरणशास्त्रे शब्दकोशे चास्य आधिपत्यं विद्वत्सु विदितमास्ते। संपूर्ण शब्दकोशः अस्य शिशुपालवधे महाकाव्ये साधु समाहितोऽस्ति। अतएव उच्यते अस्य विषये नवसर्गगते माघे नवशब्दो न विद्यते। परन्तु पाण्डित्य प्रदर्शनेन महाकाव्यमिदं सुतरां क्लिष्टं सञ्जातम् अस्ति। प्रौढ विद्वांसः एवास्य यथेष्टमानन्दम् अनुभवन्ति। अस्य कठिन काव्यमवलोक्य कवयोऽपि हतोत्साहिता भवन्ति। काव्यकरणे तेषाम् उत्साहः मन्दः सञ्जायते। अतएव निगदितं केनचित् समालोचकेन, माघेन विघ्नितोत्साहा नोत्सहन्ते पदक्रमे, माघेन विघ्नितोत्साहा कवयो यथा। श्रमसाध्यमपि इदं काव्यं चमत्कार पूर्णमिति कवेः शक्तिमत्ता स्फुटा। माघकाव्ये स्पष्टता, मधुरता, ऊर्जस्वलता च सर्वत्र प्रकटीभवन्ति। वीरोक्तिकेषु त्वस्य विशिष्टा प्रभावशालिता दृश्यते। अनृतां गिरं न वदसीति जगति पठैः विभुष्यते। नित्यमथ च हरिर्मर्त्यस्तव कर्मणैव विकसत्य सत्यता। महाकाव्यस्य प्रधानो रसो वीरोऽस्ति। अस्य रसस्याभिव्यञ्जने स पूर्णसफलाम् अभिजगाम। महाकाव्येऽस्मिन् प्रतिष्ठानं श्रीकृष्णस्य उत्साहो दृश्यते। शिशुपालो अत्र आलम्बन विभावः। कवि कुलललाम भूतस्य माघस्य श्रृंगारिक पदावलिरपि नितरां मुग्धीकरोति विदग्धान्।
कवि कुलगुरु कालिदासस्य रचनासु उपमालंकारस्य प्राधान्यं भारवेह किरातार्जुनीये महाकाव्ये अर्थगौरवस्य वैशिष्ट्यं लालित्यस्य चमत्कारः विलसति तरां नितरां। परन्तु माघस्य जगत्प्रख्याते महाकाव्ये शिशुपालवधे उपर्युक्तानां त्रयाणाम् अपि गुणानां समन्वयः सहृदयस्य पाठकस्य मनः आह्लादयति। कथितमस्ति उपमा कालिदासस्य भारवेरर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः। अस्मिन् प्रसंगे तथ्यमिदम् अवश्यमेव ध्यातव्यं यत् माघापेक्षया निर्दिष्टाः कवयः हीनाः न सन्ति। सूक्तेः अस्याः अयम् एवाशयः अस्ति माघस्य पाण्डित्यं विलक्षणमासते यतो हि तस्य काव्ये त्रयाणां गुणानां श्लाघनीयः समाहारो वर्तते। माघे सुरुचिपूर्णः शतशः उपमाः समुपलभ्यन्ते। तत्र क्वचित् शास्त्रीयं ज्ञानं, क्वचित् काव्यगौरवं, कुत्रचित् नीतिशास्त्रतत्त्वं, क्वचिच्च विविधविद्या मर्मज्ञत्वं तस्य गौरवं प्रथयति। अत्र सोदाहरणं कतिपय वैशिष्ट्यानि सहृदयजनप्रीतये उपस्थाप्यन्ते। यथा रघुवंश महाकाव्ये संचारिणी दीपशिखैव रात्रौ इति पूर्णोपमा समन्वित श्लोकस्य विन्यासेन कालिदासः दीपशिखा इत्युपाधिना विद्वद्भिः विभूषितः। तथैव उदयति विततोर्ध्वरश्मिरज्जा वहिमरुचो हिमधाम्नि याति चास्तं वहति गिरिरयं विलम्बे घण्टाद्वय परिवारित वारणेन्द्र लीलाम् इत्यस्मिन् रमणीये पद्ये उपन्यस्त अभिनव कल्पना वैभवेन आह्लादितो विद्वद्वर्गः महाकविं माघं घण्टा माघ इत्युपाधिना विभूषितवान्। अत्र प्रभातकालस्य सुभव्यवर्णनम् अस्ति। माघस्य शास्त्रीयः उपमालंकारो विलक्षणः विद्वज्जनप्रमोदावहश्च। अनुत्सूत्रपदन्यासा सद्वृत्तिः सन्निबन्धना शब्दविद्येव नो भाति राजनीतिर्पशपशसा। माघस्योपमा यथा निमज्जयन्ति रसिकान् आनन्दसागरे पाययन्ति लोकोत्तररसधारां चमत्कुर्वती चेतांसि विपश्चिताम् उपदिशन्ति चान्यन्यसदृशान् उपदेशान् आविष्कुर्वती वा विविधभावावेशान् उपजनयन्ति यादृशं प्रभावं सहृदय हृदय पटलेषु प्रतिभाति न तथा अन्येषाम्। माघः उपमा प्रयोगेण काव्यशास्त्रस्य संगीतशास्त्रस्य च महत्त्वं प्रकटयति। वर्णैः कतिपयैरेव ग्रथितस्य स्वरैरिव अनन्तावाङ्गमयस्याहो गेयस्य विचित्रता। पीतयज्ञोपवीतं धारयन् तुषारतुल्यो नारदः तथैव शोभते यथा सदरर्थो विद्युद्गणैः शुभ्रवर्णमेघः कृतोपवीतं हिमशुभ्रमुच्चकैः घनं घनान्ते तडितां गणैरिव। पयोधरान् अधोधः समूढकर्पूरपरागपाण्डुरः नारदः भस्मलिप्ताङ्गः गजचर्म धारयन् शुभ्रवर्णः शिव इव प्रतिभाति स्म। नवानधोधः बृहतः पयोधरान् समूढकर्पूरपरागपाण्डुरं क्षणं क्षणोक्षिप्तगजेन्द्रकृत्तिना स्फुटोपमं भूतिसितेन शम्भुना। अत्रोपमालंकारस्य प्रयोगः परमरमणीयो अस्ति। एतेन सहृदय पाठकः परमानन्दस्य अनुभवं करोति। माघकाव्ये उपमायाः बहूनि एतादृशानि रम्याणि उदाहरणानि सन्ति। एतैश्च सिद्ध्यति यदि देशः कविः उपमा प्रयोगे प्राप्त विशिष्ट कौशलोऽस्ति नूनम्। चूडान्त वैदुष्य पूर्णेऽस्मिन् महाकाव्ये अर्थगौरवस्य बाहुल्यं दरीदृश्यते। माघे अर्थगौरान्वितानां श्लोकानां महती परंपरा वर्तते। पदे पदे अर्थगौरवं विलसति। द्वितीय सर्गे तु प्रतिपदम् अर्थगौरवस्य दर्शनं प्राप्यते। अत्र तस्य विविधशास्त्रज्ञता कल्पना काम्यत्वं भावोत्कर्षः
सूक्ष्मेक्षण दक्षता नीतिज्ञता व्यवहार पटुत्वं च समीक्षते। तस्य कतिपयानि हृद्यानि पद्यानि सुभाषित रूपेण प्रयुज्यन्ते। विधौ प्रतिकूलतामुपगते बहुसाधनतामपि विफलतां याति। प्रतिकूलतामुपगते हि विधौ विफलत्वमेति बहुसाधनता। अवलम्बनाय दिनर्भर्तो भून्न परितिष्यतः करसहस्रमपि। जीवने न केवलं सुख संपद एव तत्र दुःख विपदोऽपि वर्तन्ते। आयान्ति तत्र विविधानि विचित्रतराणि परिवर्तनानि हाहाकारमयानि उत्कटोल्लासमयानि च। संसारोऽयं सुखे भवति सुहृत् न च दुःखे इत्येतत् उपदिशन् कृपालुः कविः अस्ताचलं गतस्य सूर्यस्य स्मरणीयं दृश्यम् अर्थान्तरन्यासालङ्कारलङ्कृतं विधाय प्रस्तौति। मनस्विता जीवनोन्नायिका मानहीनस्य जीवनं तृणमिव तुच्छम्। अनेकशो मनस्वितायाः स्वाभिमानस्य च गुणगौरवं वर्ण्यते महाकविना। पादाहतं यदुत्थाय मूर्धानम् अधिरोहति स्वस्था देवापमानेऽपि देहिनस्तद्वरं रजः। माघकाव्यं यद्यपि दुर्बोधमास्ते तथापि पदलालित्यं भूयिष्ठं मनोज्ञं हृदयावर्जकं चास्ति। माघो वस्तुतः पदविन्यासस्य कलायाः चक्रवर्ती सम्राट् अस्ति। तस्य काव्ये पदे पदे पदलालित्यं विलोक्यते। पदसौकुमार्यं वर्णमाधुर्यं भाषायाः संगीतात्मकत्वं भावानुसारं शब्दविन्यासः भाषायाम् आरोहावरोह क्रमश्च पदलालित्यं वर्धयति। कविरयं समयानुरूपं विषयानुरूपं शब्दसमूहम् एवाङ्गीकरोति। साधारण प्रश्नोत्तर काले साधारणी वाद विवाद समये च तदनुरूपां शैलीम् एव। परं वाद विवाद समयेऽपि कविः नाति जटिलां नापि चाति कठिनां भाषाम् अङ्गीकरोति। भाषायाः संगीतमाधुर्यम् अवलोकनीयम्। माघकाव्ये वासन्तिक सुषमायाः संकेतः महता सौन्दर्येण शाब्दिध्वनिद्वारा विद्युतोदितः अस्ति। मधुरया मधुबोधितमाधवी मधुसमृद्ध समेधित मेधया मधुकराङ्गनया मुहुर्नमध्वनिभृता निभृताक्षरमुज्जगे इति इत्यादिभिः पेशल पद पंक्तिभिः वसन्तस्य कविः यच्चित्रं चित्रयितुं प्रययास तत्र न केवलं वसन्तस्यैव दर्शनं भवति। लुलितालकानां ललनाललामानापि परमानन्दकरं दर्शनमपि समवाप्नुते। एवमेव यमकालङ्कार कृतश्लोकस्य माधुर्यम्। नवपलाशपलाशवनं पुरः स्फुटपरागपरागतपङ्कजं मृदुलतान्तलतान्तमलोकयत् ससुरभिं सुरभिं सुमनोहरैः। महाकवि माघ दर्शन तत्त्ववेत्ता इति प्रतिभाति। माघकाव्यस्य प्रथम सर्गे कविः सांख्य दर्शन प्रतिपादितं पुरुष स्वरूपं श्रीकृष्ण स्वरूप वर्णन प्रसंगे एवं प्रकाशयति। उतासितारं निगृहीत मानसैः गृहीतमध्यात्मदृशा कथञ्चन बहिर्विकारं प्रकृतेः पृथक् विदुः पुरातनं त्वां पुरुषं पुराविदः। जगतः मूल कारणस्य परमेश्वरस्य कृष्णस्य प्राप्तौ के प्रत्यूहाः सन्ति कथं च तान् विजित्य मोक्ष मार्गावलम्बिनः साधकाः तस्य प्राप्तौ समर्था भवन्ति इति वेदान्त तत्त्वस्य वर्णनं श्लोकेऽस्मिन् भूयिष्ठं मनोज्ञम् अस्ति। उद्दीर्ण राग प्रतिरोधकं जनैः भिक्षणमक्षुणतयाति दुर्गमम् उपेयिषो मोक्षपथं मनस्विनस्त्वमग्र भूमिर्निरुपाय संश्रया। आस्तिकेषु दर्शनेषु यथा प्रावीण्यम् अधिजगां तथैवासौ नास्तिक दर्शनेष्वपि। समग्र संगीत शास्त्रस्य सारः एकस्मिन्नवे श्लोके साधु उपस्थापितोऽपि महाकविना। रणद्भिर्राघट्टन्नया नभस्रुतः
पृथक् भिन्न श्रुतिमण्डलैः स्वरैः स्फुटीभवद्ग्राम विशेषमुक्षणाम् अवीक्षमाणम् महतिम् मुहुर्मुहुर्। प्रकृति माध्यमेन चिरन्तनं सत्यं समुद्घाटयन् लिखति महाकवि माणिगदन्त इतीव शरीरिणां शरदि हंसरवाह परुषीकृत स्वर मयूर मयूरमणीयताम्। माघ कवेः काव्ये ऋतुवर्णनस्य वनविहारस्य जलक्रीडायाः सन्ध्यायाः प्रभातवेलायाः विलासिनीनां शृङ्गारचेष्टायाश्च यानि चारुतराणि चित्राणि चकाशते तानि साहित्य संसारस्य श्रेष्ठनिधित्वेन सहृदय सुधियो मन्यन्ते। कविर्यद् वर्णयितुम् उपक्रमते तत्र न केवलं वर्णनीयः पदार्थः एव स्वशोभायाम् अनुपमया रसिकानां चेतांसि चोरत्यपि तु अन्यानि बहूनि सौन्दर्याणि स्वकीयान् अवदातान् विलासान् उपायनीकृत्य भावुकान् नितरां रमयन्ति। माघः स्वभावोक्तेश्च कुशल चित्रकारो वर्तते। स्वभावोक्तिम् आचार्या अलङ्कारेषु गणयन्ति, परं राजानक कुन्तकस्तु तस्याः अलङ्कार्यत्वमेव मन्यते। स्वभावोक्तेः उत्कृष्टतमा सफलता तदा मता भवति यदा वर्णस्य विषयस्य चित्रं पाठकस्य मानसपटले यथा यथातया अवतरितुम् अर्हति। अस्य कवेः स्वभावोक्तिषु राजते इयमेव विशिष्टता। नैतादृशी विशिष्टता अन्येषु कलावादिषु कविषु दृश्यते। स्वभावोक्त्यां द्वावेव कवि विश्रुतौ। प्रथमः कालिदासः ततश्च द्वितीयोऽयं माघः। पंचमे एकादशे द्वादशे अष्टादशे च सर्गे स्वभावोक्तेः कतिपयानि चित्राणि तु अतिसुन्दराणि दृश्यन्ते। माघस्य रचनायां सारल्यम्, अलङ्काराणां नूतनत्वं, श्लेषस्य चित्रालङ्काराणां वैचित्र्यं सर्वत्रैव समुपलभ्यते। प्रतिस्थलं वर्णितान् उपमातिशयोक्तिरूपकोत्प्रेक्षा दृष्टान्तादीनाम् अलङ्काराणां समुचितः सन्निवेशः अद्वितीयां छटां विदधाति। महाकवि माघो वस्तुचित्रणे सिद्धहस्तः। अस्य वस्तुचित्रणे नवीनता, सरसता, मधुरता च विराजन्ते। शिशुपालस्य स्वरूपं शौर्यं च कविरेवं उल्लिलेख। सबाल आसीत् वपुषा चतुर्भुजो मुखेन पूर्णेन्दुनिभस्त्रिलोचनः युवा कराक्रान्त महीभृदुच्चैकैः उच्चकैः असंशयं सम्प्रति तेजसा रविः। महाकवि माघः गौडी पाञ्चाली रीति प्रयोगे सिद्धहस्तः। अस्य वैदर्भी रीति विन्यासोऽपि मधुरः श्लाघ्यश्च। महाकवि माघस्य भाषा यथास्थानं परिष्कृता, सरला, प्राञ्जला, प्रौढा, पाण्डित्यपूर्णा, उद्दामा, हृदयानवद्या च। भाषायाः लावण्यं, माधुर्यं, गाम्भीर्यं च सर्वत्रैव दृश्यते। पदानां ललितविन्यासस्तु निस्सन्देहं प्रशंसनीयः। माघस्य पदशय्या तथा रुचिरास्ते यत् कश्चिदपि शब्दः स्वस्थानात् निराकर्तुं न शक्यते। भाषायां कवेः असाधारणाधिकारः। अस्य भाषायाः नवीनाः शब्दाः सर्वत्रैव दरीदृश्यन्ते। शिशुपालवधस्याध्ययनेन पाठको अनेक नूतन शब्दैः सहसैव परिचयं कर्तुमर्हति। कविरसौ सत्रिप्रत्यान्त शब्दानां लिट्लकारस्य प्रयोगे परं प्रवीणः। संवादाश्च माघस्य अतिसरला ओजपूर्णाश्च भवन्ति। छन्दसां प्रयोगे सुकविः माघो भारविं कालिदासम् अपि अतिक्रमते। अयं विविधानि भूयिष्ठानि च छन्दांसि प्रयुञ्जानः प्राप्यते। सर्वेषाम् अपि छन्दसाम् अद्भुतं सफलं च प्रयोगं विदधाति। पंचमे सर्गे प्रयुक्ता वसन्ततिलका किञ्च एकादशे मालिनी नितरामेव सुन्दरतां वहतः।
माघस्य श्रुतिविषयकं ज्ञानं प्रशंसनीयं वर्तते। प्रातःकालीनम् अग्निहोत्रं वर्णयता कविना हवन कर्मणि आवश्यकी सामधेनी ऋचा उल्लिखिता। महाकवि माघानुसारं शत्रुस्तु वर्धमानो नोपेक्षणीयः। यतो वर्धमानो रोगः शत्रुश्च तुल्यावेव हानुप्रदौ नीतिविद्भिः उदाहृतौ। उत्तिष्ठमानस्तु परो नोपेक्ष्यः पथ्यमिच्छता समौः श्रेष्ठराम्नातौ वर्त्स्यन्तावामय स च। यथा कालिदासो वागर्थाविव संपृक्ताविति यथा च भारवीः प्रसन्न गंभीर पदा सरस्वती ते निगदन् शब्दार्थौ निर्दिशते तथैव माघोऽपि नालम्बते दैष्टिकतां न निषीदति पौरुषे शब्दार्थौ शतकविरिव द्वयं विद्वानपेक्षते। इति रूपेण काव्याधिकरणं काव्यशरीरं व्यावनक्ति। माघेन बहुधा व्यङ्ग्यभङ्ग्योपमादि माध्यमेन काव्यतत्त्वानि निर्दिष्टानि सन्ति। एतेन तत्समीहितं काव्यस्वरूपं स्फुटीभवति। परिभाषास्वरूपमपि तन्मनसि विद्यते। यथा परितः प्रमिताक्षरापि सर्वं विषयं व्याप्तवती गता प्रतिष्ठां न खलु प्रतिहन्यते कुतश्चित् परिभाषेव गरीयसे यदाज्ञा। रमणीयार्थ प्रतिपादकः शब्दः काव्यं भवतीति पंडितराजः। वक्राभिधेय शब्दोक्तिरिष्टां वाचाम् अलङ्कृतिरिति च भामहो वक्ति। प्रतिभां महत्त्वम् उभौ अपि स्वीकुर्वाते। माघस्य कथनेन एतयोः संवादो दृश्यते। रमणीयता च लोकोत्तर ह्लादजनक ज्ञानगोचरेति। रमणीयता अर्थो व्याधायि पंडितराजैः, किन्तु माघस्य रमणीयता स्वरूपमेव वरीवर्ति। क्षणे क्षणे यन्नवतामुपैति तदेव रूपं रमणीयतायाः। महाकविः माघो न केवलं काव्यतत्त्वाख्यायनं करोति अपि तु राजशेखरादि कविः चर्यापि निरूपयति। माघस्य सूक्तिषु समापि आनन्दनिस्यन्दिनी। ऋतेरभिक्षालयुतं क्षमेतकः क्षापातमस्काण्डमलीमसंनभः गृहानुपैतिं प्रणयादभिप्सवो भवन्ति नापुण्यकृतां मनीषिणः। सतीव योषित् प्रकृतिः सुनिश्चला पुमांसमभ्येति भवान्तरेष्वपि इति प्रभृतयः। माघस्यैतत् काव्यं शिशुपालवधं सत्यमेव अतिरमणीयं भावभाषोत्कर्ष समृद्धमस्ति। कविना नेन पूर्ववर्तिनां कविनां स्पर्धया यशोतिक्रान्तुं सफलमेव यतितमस्ति। ज्ञानराशिः खलु माघकाव्यं समुद्र इव रत्नाढ्यं महाकाव्यमिदं। विपुलकाव्याभ्यासं विना अस्य रहस्यं नैव ज्ञातुं शक्यते। वस्तुतः महाकाव्यमिदं कवीनां काव्यरसमरमज्ञानां प्रकाण्डविदुषां चास्ते। अस्य रसास्वादं ते एव कर्तुं शक्नुवन्ति ये चिरकालमस्य परिशीलनं मननं च कुर्वन्ति। माघस्य कीर्तिः खलु विश्वव्यापिनी कल्पान्तिस्थायिनी चास्ते। चिरं विलसतां माघकाव्यं काव्यरसमरमज्ञानां सहृदयानां हृदि। वस्तुतः एतादृशः महाकविः सर्वदा चाभिनन्दनीयः अभिवन्दनीयश्च। जयन्ति ते सुकृतिनः रससिद्धाः कवीश्वराः नास्ति येषां यशः काये जरा मरणजं भयम्। शिशुपालवध काव्यमिदमाश्रित्य गवेषणायाः केयं भूमिः स्यात् इति विचारणे बहुविधाः विषयाः दृष्टिपथम् आयान्ति। महाकवेः शब्द प्रयोग चातुरीं दर्शम् इदम् अनुभूयते यत् काव्यस्यास्य ध्वनि विज्ञान दृष्ट्या, रूप विज्ञान दृष्ट्या, अर्थ विज्ञान दृष्ट्या, पद विज्ञान दृष्ट्या च अध्ययनं भवेत्। काव्येऽस्मिन् अनेकविध शास्त्राणां तत्त्वानि
समवलोक्यन्ते तस्मात् माघकाव्ये वर्णितानां राजनीतिशास्त्र अर्थशास्त्र कामशास्त्रादीनां तत्त्वानां वर्तमानकालीन राजनीत्यर्थनीति कामाचार दृष्ट्या तुलनात्मकं समीक्षणं कर्तुं शक्यते। वर्तमानकालीना लोकतांत्रिकी व्यवस्था माघकाव्ययोः मध्ये कीदृशं साम्यं वैषम्यं वा द्वयोः उपयोगि अनुपयोगि तत्त्वानाम् आकलनं गवेषणायाः विषयः स्यात्। शिशुपालवध महाकाव्ये यादृशी शब्दयोजना वर्तते, यादृक्विधानां छन्दसां प्रयोगः दृश्यते, तत्र निश्चयेन तस्य गेयताम् आश्रित्य संगीतशास्त्र दृष्ट्या अध्ययनं विधेयम्। महाकविः माघस्य सूक्ष्मेक्षिका प्रकृतिनिरीक्षणे महन्नैपुण्यं भजते, तस्मात् तत्र काव्ये वर्णितं वानस्पतिकं वैभवम् आधुनिक वनस्पति विज्ञान दृष्ट्या आयुर्वेदस्य औषधि विज्ञान दृष्ट्या च आकलयितुं शक्यते। महाकवेः महनीये काव्यग्रन्थेऽस्मिन् बहुषु पद्येषु यादृशं रमणीयं चित्रं चित्रितं कालिदासस्य मेघदूते कुमारसम्भवे वा अन्येषां कवीनां पद्येषु अपि तादृशी प्रवृत्तिः अवलोक्यते। अतएव चित्रकलात्मक सौन्दर्य दृष्ट्या माघकाव्यस्य समीक्षणं किं वा अन्यकाव्यैः समं तुलनात्मक दृष्ट्या अस्य अध्ययनं विधातुं शक्यते। पाश्चात्य काव्य शास्त्र दृष्ट्या यथा बिंब विधान सौंदर्य कल्पना औदात्य तत्वादि विविध विचार सरणमवलंब्य काव्यस्यास्य समीक्षणम् अन्वेषणस्य नूतनानि द्वाराणि समुद्घाटयते इति शम्। धन्यवादाः, प्रणामाः। महदिदं व्याख्यानम् आसीत् महाकवि माघ विषये यज्ञानम् अस्माभिः प्राप्तं तज्ज्ञानं वस्तुतः अस्माकं कृते मोदाय एव। वस्तुतः महाकविर्माघः सर्वान् अपि अतिशेते। अयं महाकविः राजनीतिवर्णने, प्रशासनवर्णने, धर्मशास्त्रवर्णने, प्रकृतिवर्णने, चित्रवर्णने, अलङ्कारवर्णने, रसवर्णने, सम्पूर्णेऽपि वर्णने अयं पटुः वर्तते। केवलम् एकमेव महाकाव्यं विलिख्य शिशुपालवधं महाकाव्यं यादृशं महाकाव्यं वर्तते तादृशं महाकाव्यं प्रायः दुर्लभम् एव अस्ति। एतादृशं महाकाव्यं विलिख्य महाकविर्माघः इदानीम् अमरत्वं तत्र ते अयं महाकवि माघः अमरत्वं प्राप इति नास्ति अत्र सन्देहावसरः। भवताम् एतादृशं महनीयं गवेषणापूर्णं वैदुष्यपूर्णं च व्याख्यानं श्रुत्वा वयं सर्वेपि आह्लादिताः जाताः। एवञ्च अत्र भवतां व्याख्याने कश्चन विशिष्टांशः अपि वर्तते। सः विशिष्टांशः वर्तते यत्र भवद्भिः महाकविर्माघविषये सम्पूर्णं तत्र शिशुपालवधस्य आलोडनं विधाय यत् किमपि अत्र प्रस्तुतं तत् सर्वम् अपि अस्माकं कृते महज्ञानाय अस्ति। अत्र भवद्भिः अत्र कथितमस्ति यत् अत्र अनुसन्धानस्य महती आवश्यकता वर्तते। वस्तुतः किं भवति, श्लोकम् उद्धृत्य श्लोकान्वयं श्लोकभावार्थपुरस्सरं व्याख्या करणीया इति एतादृशाः प्रश्नाः समागच्छन्ति। अयं तु कश्चन भिन्नः क्रमः वर्तते।
परञ्च अस्मिन्नेव अनुसन्धानक्रमे अस्मिन्नेव गवेषणाक्रमे अस्माभिः किम् आलोचनीयम् अस्माभिः एतद् आलोचनीयं वर्तते यत् शिशुपालवधे ग्राम्यजीवनम् अस्ति राजस्थानस्य यत् ग्राम्यजीवनं शिशुपालवधे महता वैभवेन श्रीमाघेन तत्र अकारि तद् वस्तुतः अत्यन्तं वैदुष्यपूर्णम् अत्यन्तं प्रशंसनीयम् अत्यन्तम् आह्लादकरम् अत्यन्तं नितान्तम् अत्यन्तं नवीनम् अभिवर्तते। उष्ट्राणां यादृशी गतिः उष्ट्राणां प्रचारः उष्ट्राणां प्रसरः उष्ट्राणां तत्र गतिविषये कृषकाणां जीवनविषये यत् तत्र शिशुपालवधे यत् महत्त्वं तेन निर्देशि तत् महत्त्वपूर्णम् अस्ति। इदं व्याख्यानम् अस्माकं कृते अस्माकं सर्वेषां कृते लाभाय अस्माकं सर्वेषां कृते मोदाय अस्माकं सर्वेषां कृते आनन्दप्रदाय वर्तते। भवताम् आचार्याणां धनञ्जय वासुदेव द्विवेद महाभागानाम् अहं पौनपुन्येन अत्र कृतवेदित्वं समर्पयामि आधमर्ण्यं च बिभर्मि धन्यवादान् च प्रकटयामि। इदानीं धन्यवाद समर्पणाय अहमेव साक्षात् अत्र उपस्थितो अस्मि। अत्र ये समुपस्थिताः सन्ति ते सन्ति अस्माकम् आचार्याः अस्माकं पूज्याः श्रद्धेयाः आचार्याः धनञ्जय वासुदेव द्विवेद महाभागाः। तैः महाभागैः स्वनामधन्यैः धनञ्जय वासुदेव द्विवेद महाभागैः यत् प्रभावपूर्णं व्याख्यानम् अस्माभिः प्रदत्तम् अस्मान् सर्वानपि तत्र प्रदत्तमस्ति। तद्व्याख्यानं नितान्तम् अभिनवम् अस्ति नितान्तं गवेषणापूर्णं वर्तते। तदर्थं तेभ्यः आचार्यवर्येभ्यः सनमनम् अहं कार्तज्ञं बिभर्मि आधमर्ण्यं च विज्ञापयामि कृतिवेदित्वं च प्रकटयामि। अत्र समुपस्थिताः सन्ति अस्माकं कुलगुरवः आचार्याः पूज्याः श्रद्धेयाः महान्तः साहित्यिकाः विलक्षण शेमुषिकाः आचार्याः हरे कृष्ण शतपथी महाभागाः। तेभ्यः आचार्येभ्यः वन्दनीयेभ्यः देशिकेन्द्रेभ्यः प्रणतिपुरस्सरम् अहं साभिवन्दनपूर्वकम् अहं कृतवेदित्वं समर्पयामि। अत्र पुनः उपस्थिताः सन्ति प्रख्यातनामधेयाः आचार्याः अस्माकं ज्येष्ठाः अस्माकं पूज्याः अस्माकं वरेण्याः अस्माकं शास्त्र उपदेष्टारः आचार्याः प्रमोदचन्द्रमिश्र महाभागाः सन्ति। तेषां विषये किं वा वक्तव्यं यादृशं सरसं सरलं सुमधुरं स्वागतभाषणं तैः अत्र अकारि। तेभ्यः आचार्यवर्येभ्यः पादवन्दनपूर्वकम् अहं प्रणतिपुरस्सरम् अहं कृतवेदित्वं समर्पयामि आधमर्ण्यं च बिभर्मि पुनश्च हार्दान् धन्यवादान् कटयामि। पुनश्च अत्र समुपस्थिताः सन्ति अस्य महनीयस्य सर्वस्यापि कार्यक्रमस्य अस्य ज्ञानयज्ञस्य वस्तुतः किं भवति किम् अधिकं किमपि अत्र न वक्तव्यं वर्तते परञ्च यत् सत्यम् अस्ति तद् ब्रवीमि। एतादृशस्य महनीय यज्ञ कार्यक्रमस्य ज्ञानयज्ञस्य ये आदर्शभूताः सन्ति ये समन्वयकाः सन्ति ते सन्ति अस्माकम् आचार्याः पूज्याः बुद्धेश्वर षडङ्गी महाभागाः। वस्तुतः तेषाम् इदं लक्ष्यम् अस्ति। तेषां लक्ष्यम् अहं जानामि सम्यक्तया अहं जानामि अहं परिचिनोमि। तेषां यद् लक्ष्यमस्ति तेषाम् इदं लक्ष्यमस्ति यद् संस्कृतस्य विकासः कथम् अस्माकं देशे भवेत्। ये युवानः सन्ति ये युवानः विद्यार्थिनः सन्ति तेषां मुखे संस्कृतं कथम् आगच्छेत् इति तेषाम् अयम् आग्रहः वर्तते। तेषाम् इदं लक्ष्यम् अस्ति तेषाम् इदं कर्तव्यम् अस्ति तेषाम् इदं दायित्वम् अस्ति। इदं कर्तव्यम् इदं दायित्वं च ते सर्वदा पालयन्ति।
इति एतादृशाः सन्ति अस्माकं बुद्धेश्वर षडङ्गी महाभागाः। तेभ्यः आचार्येभ्यः महाशयेभ्यः श्रद्धेयेभ्यः पूज्यवर्येभ्यः सनमनम् अहं कृतवेदित्वं समर्पयामि। एवञ्च अत्र मङ्गलाचरणम् आचरितं दुर्गाशरण रथ महाभागेभ्यः बहु सुन्दरं मङ्गलाचरणम् एभिः कृतं। तेभ्यः दुर्गाशरण रथ महाभागेभ्यः अस्माकं अग्रजेभ्यः अनुजेमि। पुनश्च शान्ति पाठाय अहम् आवाहयामि डॉक्टर उमाकान्त पंडा महोदयान्। ते अत्र समागच्छन्तु। शान्ति पाठेन अस्मान् सर्वान् अपि आनन्दयन्तु। डॉक्टर उमाकान्त पंडा महाभागाः सादरम्। ते आगच्छन्ति ते इदानीं। आवाज नहीं आ रही सर? हाँ, ओम यौ शान्तिरन्तरिक्ष। आगच्छन्ति आगच्छन्ति हाँ हाँ अस्माभिः बहु शोभनः अयं कार्यक्रमः। प्रायशः ये शिशुपालमध्ये ये अंशाः सदा सर्वदा अस्माभिः पठ्यन्ते, ये अंशाः विस्मृताः तेषां सम्यक् आलोडनं जातम् और केषु केषु क्षेत्रेषु गवेषणा अपेक्षते वयं कर्तुं प्रभवामः। तत्सर्वमेव अवश्यमेव आचार्य उपस्थापितम्। अत्र आचार्यः राधावल्लभ प्रमाणः सन्ति। अन्येपि राधामाधव दास महोदय अन्यः कुलपतिचराः अस्माभिः संयुक्ताः सन्ति। प्रीति पुजारा महोदय, तनु सिंह महोदय, बहवः विद्वांसः एव सन्ति। सत्यनारायण आचार्य वजा, कुलदीप कुमार महोदयाः, सर्वेभ्यः धन्यवादान्। इदानीम् आगामि भानुवासरे वयं श्रोष्यामः यत् श्रीहर्षकृत नैषधीयचरिते गवेषणाधारा। नैषधीयचरितस्य ये अंशाः इदानीं यावत् गवेषिताः ते अंशाः आगमिष्यन्ति। पुनश्च कुत्र अस्माकं तु गवेषणा अपेक्षते तस्मिन् विषये चर्चा भविष्यति। विद्वांसः आगमिष्यन्ति। इदानीं मनोरञ्जन अस्माकम् उमाकान्तपण्डा महोदयाः एव शान्तिमन्त्रम् उपस्थापयन्ति। श्री गुरुभ्यो नमः। हरिः ओम्। ओम देहो शांति अंतरिक्षम शांति पृथिवी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम आचार्येभ्यः उमाकान्त पंडा महाशयेभ्यः प्रवन्दनानि धन्यवादाः अत्र समर्प्यन्ते। ये अत्र संयुक्ताः सन्ति तेभ्यः सर्वेभ्यः प्रणामाञ्जलिपूर्वकं कृतवेदित्वं समर्पयामि। आधमरण्यं च अहं धारयामि। पुनश्च अस्य कार्यक्रमस्य ये समन्वयकाः सन्ति आचार्याः बुद्धेश्वर षडङ्गी महाशयाः, तैः अयम् अवसरः मह्यं
मह्यं प्रदत्तः तेभ्यः अहं धन्यवादान् पुरस्करोमि। सर्वेभ्यः आगतेभ्यः महाशयेभ्यः धन्यवादाः। पौनः पुन्येन धन्यवादाः धन्यवादाः धन्यवादाः। जयतु संस्कृतं जयतु भारतं। पुनः भानुवासरे वयं सर्वेपि तत् मिलामः। नैषधीयचरिते गवेषणाधारा किं किं तत्र वैशिष्ट्यं वर्तते इति विषये महनीयं व्याख्यानं भविता। तत्र सर्वेपि आगच्छन्तु इति प्रार्थयामि। नमो नमः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् ॐ शान्ति सर्वेभ्यः धन्यवादाः। सर्वेभ्यः नमो नमः। नमो नमः। मिलामः भानु